पूर्णाहुति आरंभ करा ओम नमो भगवते जगन्नाथाय वर्तमान हमारा आरंभ करागला पुण्याहं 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 एवमस्तु विज्ञापयमुच्यताम् गोब्राह्मणेभ्यः शुभं भवतु राज्यः प्रजानां शान्तिर्भवतु कौशिकसगोत्रेण श्रीमता सुभकान्तदेव सर्वनामया वत्ससगोत्रास्मद्यजमानस्य श्रीनिरञ्जनवर्मणः तस्या धर्मपत्न्या श्रीमत्या सौदामिनी धर्मण्या अपत्यादिनां स्वहितेन सपरिवारवर्गाणां काश्यपादि नानागोत्राणां नानानामधीयकानां धर्म वर्म गोत्र दासानाम् अबालवृद्धवनितानां प्रति अस्य अंचलवासिनां अस्य ग्रामवासिनां मूर्धानदेवोरतिं पृथिव्या वैश्वानरुदाजातमग्निं कविं सम्राजमतिधीजनानां मासन्नपात्रं जनयन्तु देवाः विक्रणावः समृद्धं सदक्रतो पुनर्त्वादित्यारुद्रावसवसमिधतान् पुनर्ब्रह्माणुलक्षे ऋतेन तन्तनुवर्धयस्व सत्यासन्तोः यजमानस्य पुनर्ब्रह्माणुलक्षे ऋतेन तन्तनुवर्धयस्व सत्यासन्तु जगमानस्य पूर्णकामारुद्रावसवसमिधतान् पुनर्ब्रह्माणु सत्यासन्तु जगमानस्य पूर्णकामा पुनस्त्वादित्यारुद्रावसवसमिधतान् वसुनित्यके घृतेन तन्तनुवर्धयस्व सत्यासन्तु जगमानस्य पूर्णकामा